श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 50 सर्गः। तं शब्दमवसुप्तस्तु जटायुरथ शुश्रुवे निरीक्ष्य रावणं क्षिप्रं वैदेहीं च ददर्श सः। ततः पर्वतकूटाभः तीक्ष्णतुण्डः खगोत्तमः वनस्पतिगतः श्रीमान् व्याजहार शुभां गिरम्। दशग्रीव स्थितो धर्मे पुराणे सत्यसंश्रयः जटायुर्नाम नाम्नाहं गृध्रराजो महाबलः। राजा सर्वस्य लोकस्य महेन्द्रवरुणोपमः लोकानां च हिते युक्तः रामो दशरथात्मजः। तस्यैषा लोकनाथस्य धर्मपत्नी यशस्विनी सीता नाम वरारोहा यां त्वं हर्तुमिहेच्छसि। कथं राजा स्थितो धर्मे परदारान् परामृशेत् रक्षणीया विशेषेण राजदारा महाबला। निवर्तय मतिं नीचां परदाराभिमर्शनात् न तत्समाचरेद्धीरः यत्परोऽस्य विगर्हयेत्। यथात्मनस्तथान्येषां दारारक्ष्या विमर्शनात्। अर्थं वा यदि वा कामं शिष्टाः शास्त्रेष्वनागतम् व्यवस्यन्त्यनुराजानं धर्मं पौलस्त्यनन्दन। राजा धर्मस्य कामस्य द्रव्याणां चोत्तमो निधिः। धर्मः शुभं वा पापं वा राजमूलं प्रवर्तते। पापस्वभावश्च फलः कथं त्वं रक्षसां वरा ऐश्वर्यमभिसम्प्राप्तः विमानमिव दुष्कृतिः। कामं स्वभावो यो यस्य न शक्यः परिमार्जितुं न हि दुष्टात्मनामार्यम् आवसत्यालये चिरम्। विषये वा पुरे वा ते यदा रामो महाबलः नापराध्यति धर्मात्मा कथं तस्यापराध्यसि। यदि शूर्पणखा हेतोः जनस्थानगतः खरः अतिवृत्तो हतः पूर्वं रामेणाक्लिष्टकर्मणा। अत्र ब्रूहि यथा तत्त्वं को रामस्य व्यतिक्रमः यस्य त्वं लोकनाथस्य भार्यां हृत्वा गमिष्यसि। क्षिप्रं विसृज वैदेहीं मात्वा घोरेण चक्षुषा दहेद्दहनभूतेन
वृत्रमिन्द्राशनिर्यथा सर्पमासी विषं बद्ध्वा वस्त्रान्तेनावबुध्यसे ग्रीवायां प्रतिसक्तं च कालपाशं न पश्यसि। सभारः सौम्यभर्तव्यः यो नरं नावसादयेत् तदन्नमपि भोक्तव्यं जीर्यते यदनामयम्। यत्कृत्वा न भवेद्धर्मः न कीर्तिर्न यशो भुवि शरीरस्य भवेत्खेदः कस्तत्कर्म समाचरेत्। षष्टिर्वर्षसहस्राणि मम जातस्य रावण पितृपैतामहं राज्यं यथावदनुतिष्ठतः। वृद्धोऽहं त्वं युवा धन्वी सशरः कवची रथी तथाप्यादाय वैदेहीं कुशली न गमिष्यसि। न शक्तस्त्वं बलाद्धर्तुं वैदेहीं मम पश्यतः हेतुभिः न्यायसंयुक्तैः ध्रुवां वेदश्रुतिमिव। युध्यस्व यदि शूरोऽसि मुहूर्तं तिष्ठ रावण शयिष्यसे हतो भूमौ यथा पूर्वं खरस्तथा। असकृत्संयुगे येन निहता दैत्यदानवाः न चिराच्चिरवासास्त्वां रामो युधि वधिष्यति। किं नु शक्यं मया कर्तुं गतौ दूरं नृपात्मजौ क्षिप्रं त्वं नश्यसे नीच तयोर्भीतो न संशयः। न हि मे जीवमानस्य नयिष्यसि शुभामिमां सीतां कमलपत्राक्षीं रामस्य महिषीं प्रियाम्। अवश्यं तु मया कार्यं प्रियं तस्य महात्मनः जीवितेनापि रामस्य तथा दशरथस्य च। तिष्ठ तिष्ठ दशग्रीव मुहूर्तं पश्य रावण युद्धातिथ्यं प्रदास्यामि यथा प्राणं निशाचरा। वृन्तादिव फलं त्वां तु पातयेयं रथोत्तमात्। इति आर्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 50 सर्गः।